नमो भगवते वासुदेवाय। श्रीमद्भागवतं प्रथमस्कन्धः अथ एकोनविंशोऽध्यायः। सूत उवाच महीपतिस्त्वदतत्कर्म गर्ह्यं विचिन्त्य यन्नात्मकृतं सुधुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसी ब्रह्मणि गूढतेजसी ध्रुवं तदो मे कृतदेवहेळनात् दुरत्ययं व्यसनं नादिदीर्घात् तदस्तु कामं त्वक निष्कृताय मे यथा न कुर्यां पुनरेव मद्धा अद्यैव राज्यं बलमृद्धकोशं प्रकोपित ब्रह्मकुलानलो मे दहत्वभद्रत्स पुनर्न मे भूत् पापीयसी धीर्द्विजदेव गोभ्यः सचिन्तयन्नित्थमथा शृणोद्यथा मुने सुतोक्तो निरकृतिस्तक्षकाख्यः स साधु मेनेन चिरेण तक्षका अनलं प्रसक्तस्य विरक्तिकारणम् अधो विहाये मम मुं च लोकं विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवामधिमन्यमान उपाविशत्प्रायममर्त्य नद्याम् या वैलसच्छ्री तुलसी विमिश्रा कृष्णाङ्घ्रिद्रेणद्वदिभाम्बुदे पुनादिलोगानुभयत्र शेषान् कस्तां न सेवेद मरिष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्यां दद्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजगुन्भुवनं पुनानां महानुभावा मुनयः सशिष्याः प्रायेण तीर्थाभिगमापदेशै स्वयं हि तीर्थानि पुनन्ति सन्तः अतिर्वसिष्ठश्च वनः शरद्वान् अरिष्टनेमिर्भृगुरङ्गिनाश्च पराशरोगादिसुधोदराम उदद्य इन्द्रप्रमथेद्मवामहौ मेधातिथिर्देवल आर्ष्टिसेनो भारद्वाजो गौतमपिप्पलादः मैत्रेय ओर्वः कवशः कुम्भयोनिर्द्वैपायनो भगवन्नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्या राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेता अभ्यर्च्य राजा शिरसा ववन्दे सुखोपविष्टेष्वदतेषु भूयः कृतप्रमाणस्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेता उभस्थितोऽग्रे विगृहीती पाणिः राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहीण यशालाः राज्ञां कुलं ब्राह्मणपादशौचात् दूराद्विसृष्टं वदगर्ह्यकर्म तस्यैव मेघस्य परावरेशो व्यासक्तचित्तस्य गृहेष्वभीष्णं निर्वेदमूलो द्विजशापरूपोऽत्यत्र प्रसक्तो भयमाशु दत्ते तम्मोपयातं प्रदियन्तु विप्रां गङ्गा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तचक्षो वा दशत्वलं गायद विष्णुगाथाः पुनश्च भूयाद् भगवद्यनन्दे रतिप्रसङ्गश्च तदाश्रयेषु महत्सु यां यामुपयामि सृष्टिं मैत्रैस्तु सर्वत्र नमो द्विजेशिभ्यः इति स्म राजाद्यवसाय युक्तः प्राचीनमूलेषु कुलेषु धीरः उदङ्मुखो दक्षिणकुल आस्ते समुद्रपत्न्या स्वसुतन्यतभारः एवं च तस्मिन् नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्खाः प्रशस्य भूमौ व्यकिरन् प्रसूनैर्मुदा महुर्दुन्दुभयश्च नेदुः महर्षयो वै समुपागता ये प्रशस्य साध्विन्नित्यनुमोदमानाः ऊजु प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपम् न वा इदं राजर्षिवर्यचित्रं
भवत्सु कृष्णं समनुव्रतेषु ये ध्यासनं राजकिरीटजुष्टं सद्यो जहुर्भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्तमहेद्य कळेबरं यावदसौ विहाय लोकं परं विरजस्कं विशोकं यास्यत्ययं भागवदप्रधानः आश्रित्य तदृशि गणवच्च परीक्षित् समं मधुच्युद्गुरुच्चाव्यलीकम् आभाषतैतानभिनन्द्य युक्तान् शुश्रूषमाणश्चरितानि विष्णोः समागता सर्वद एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहातवामुत्र च कश्चनार्थ हृदे परानुग्रहमात्मशीलम् ततश्च वपृच्छिमिमं विप्रच्छे विश्रव्य विप्रा इति कृत्यतायां सर्वात्मना म्रियमाणैश्च कृत्यं शुद्धं च तत्रामृषताभियुक्ताः तत्र भवद्भगवान् व्यासपुत्रो यदृच्छया गामडमानो नपेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टो वितश्च बालैरवधूतवेषः तं द्वष्ट्रवर्षं सुकुमारपादकरोरुबाह्वं सकल्पोलयुगात्रं चार्वायताक्षो न सतुल्यकर्ण शुभ्राननं कुम्भुः सुजातकण्ठं निगूढजत्रुं पृथुतुङ्गवक्षस मावर्तनाभिं बलिवल्गुदरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभम् श्यामं सदापि च वयोर्गलक्ष्म्या स्त्रीणामनोज्ञं रुचिरश्मितेन प्रत्युत्थितास्मे मुनयः स्वासनेभ्य तल्लक्षणज्ञा अपि गूढवर्चसं स विष्णुरातोऽधितगत आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता ह्यबुधा स्त्रियोर्भगा महासनेथोपविवेश पूजितः ससंवृतस्तत्र महान् महीयसां ब्रह्मर्षि राजर्षि देवर्षि शङ्खैः व्यरोचतालं भगवान् यथेन्दुर्ग्रहक्षतारा निकरैः परीतः प्रशान्तमासीनम् अकुण्डमेधसं मुनिं नृपो भागवतोऽभ्युपेत प्रमण्यमूर्ध्ना वकितः कृताञ्जलिर्नत्वा गिरा सुनृतयामपृच्छत् परीक्षिति उवाच अहो अद्यं वयं ब्रह्मन् तत्तो व्याकुत्र बन्धवः कृपयातिथिरूपेण भवद्भिस्तीर्थकाकृताः येषां संस्मरणात् पुंसां सद्यः शुद्ध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्शपाद शौचासनादिभिः सान्निध्यादे महायोगिन् पादकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः कृष्णपाण्डुः सुतप्रियाः पैतृश्वेसेयपित्यर्थं तद्गोत्रस्यात बान्धवः अन्यदा ते व्यक्तः गते दर्शनं न कदं नृणां नितरां म्रियमाणानां संसिद्धस्य वनीयसः अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यं मधोजप्यं यत्कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययम् नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्ष्यते ह्यवस्थानम् अपि गोदोहकरं क्वचित् सूत उवाच एवमाभाषितपृष्टः स राज्ञा श्लक्षणाया गिरा प्रत्यभाषदद्धर्मज्ञो भगवान् बादरायणिः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां प्रथमस्कन्धे शुकागमनं नाम एकोनविंशोऽध्यायः समाप्तोऽयं प्रथमस्कन्धः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरो भगवन् नमस्ते।